पीयूष वर्ष जयदेव कृतः चंद्रालोक षष्ठो मयूखः अभ्यास प्रश्नाः पूर्वं वयं रसान भावान भावभाषान पठितवन्तः एषां लक्षणम् उदाहरणानि च पठितवन्तः इदानीं कश्चित् सारांशः निर्मितः अवलोकनीयः रसाः स्थायीभावाः विभावाः अनुभावाः व्यभिचारिभावाः इयं सारिणीः छात्राः स्मर्तव्याः स्मरणीयाः यथा प्रथमरसः शृङ्गारः रतिः स्थायीभावः चन्द्रचन्द्रिकादिः विभावाः कटाक्षादि अनुभावः आलस्यैर्षादिं विना ये सन्ति ते व्यभिचारी भावाः भवन्ति द्वितीय हास्यः स्थायीभाव हासः विभाव वैरूप्यम् अनुभाव फुल्लगण्डादिः व्यभिचारी भावः अवहित्थ तृतीयः करुणः स्थायीभावः शोकः अभीष्टविप्रयोगः विभावः अनुभाव अश्रुपातः व्यभिचारी भावः ग्लानियादिः चतुर्थरसः रौद्रः स्थायीभावः क्रोधः विभावः मात्सर्यः अनुभावः हस्तनिष्पेषः व्यभिचारिभावः सम्मोहादि पञ्चमरसः वीरः अस्य रसस्य स्थायीभावः उत्साहः विभावः प्रभवादि विभाव अनुभावः स्तर्यादिः व्यभिचारिभावः गर्वादिः षष्ठरसः भयानकः अस्य स्थायीभावः भयः विभावः व्याघ्रादिः अनुभावः व्यपितादिः व्यभिचारिभावः मोहादिः सप्तमरसः विभत्सः अस्य रसस्य स्थायीभावः जुगुप्सा विभावः अनिष्टे क्षणः अनुभावः निष्टिवः व्यभिचारिभावः मोहादिः अष्टमरसः अद्भुतः अस्य रसस्य स्थायीभावः विस्मयः विभावः मायादिकः अनुभावः रोमाञ्चादिः व्यभिचारिभावः स्तम्भादिः नवमरसः शान्तः अस्य रसस्य स्थायीभावः निर्वेदः विभावः सत्सङ्गादि अनुभावः क्षमादिः व्यभिचारिभावः स्तम्भादिः अनन्तरं प्रश्नाः अभ्यासप्रश्नाः कः रससंज्ञां प्राप्नोति स्थायीभावः उत्तरं स्थायीभावः शृङ्गाररसस्य स्थायीभावः कः रतिः शृङ्गारः कतिविधः द्विविधः रसस्य कारणं किं विभावः अनुभावः किम् उच्यते कार्यः सहायभावः कः व्यभिचारिभावः प्रश्नोत्तराणि शृङ्गाररसस्य अनुभावः कः कटाक्षादिः हासः कस्य रसस्य स्थायीभावः हास्यरसस्य करुणरसस्य स्थायीभावः कः शोकः करुणरसस्य अनुभावः कः अश्रुपातः रौद्ररसस्य स्थायीभावः कः क्रोधः मात्सर्य कस्य स्थायी रसस्य विभावः रौद्ररसस्य उत्साहः कस्य रसस्य स्थायीभावः वीररसस्य वीररसस्य व्यभिचारिभावः कः गर्वादिः भयानकरसस्य स्थायीभावः कः भयम् विभत्सरसस्य स्थायीभावः कः जुगुप्सा विभत्सरसस्य विभावः कः अनिष्टे क्षणः अद्भुतरसस्य स्थायीभावः कः विस्मयः अद्भुतरसस्य अनुभावः कः रोमाञ्चः मायादिकः कस्य विभावः
अद्भुतस्य। निर्वेदः कस्य स्थायी भावः? शांतरसस्य। शांतरसस्य अनुभवः कः? क्षमादिकः। के भावाः कथ्यन्ते? देवादि विषया रतिः। व्यभिचारी भावाः कति? त्रयत्रिंशत्। भावाभासः कः कथ्यते? भावानां अनुचितरूपेण प्रयोगः। भावचतुष्टयम्। भावस्य शान्तिः, उदयः, सन्धिः, सबलता च। अर्थात् भावशान्तिः, भावोदयः, भावसन्धिः, भावसबलता च। विभावः कतिविधः? द्विविधः। कति काव्यरसाः? नव। लौकिकरसाः कति? षट्। धन्यवादाः। एतेषां सर्वेषाम् अभ्यासः करणीयः। धन्यवादाः। साधुवादाः।